अथ चतुष्षष्टितमः सर्गः। आख्याता गृध्रराजेन समुत्प्लुत्य प्लवङ्गमाः सङ्गताः प्रीतिसंयुक्ता विनेदुः सिंहविक्रमाः। सम्पातेर्वचनम् श्रुत्वा हरयो रावणक्षयम् हृष्टाः सागरमाजग्मुः सीतादर्शनकाङ्क्षिणः। अभिगम्य तु तम् देशम् ददृशुर्भीमविक्रमाः कृत्स्नम् लोकस्य महतः प्रतिबिम्बमवस्थितम् दक्षिणस्य समुद्रस्य समासाद्योत्तराम् दिशम् सन्निवेशम् ततश्चक्रुर्हरिवीरा महाबलाः प्रसुप्तमिव चान्यत्र क्रीडन्तमिव चान्यतः क्वचित्पर्वतमात्रैश्च जलराशिभिरावृतम् सङ्कुलम् दानवेन्द्रैश्च पातालतलवासिभिः रोमहर्षकरम् दृष्ट्वा विषेदुः कपिकुञ्जराः आकाशमिव दुष्पारम् सागरम् प्रेक्ष्य वानराः विषेदुः सहिताः सर्वे कथम् कार्यमिति ब्रुवन् विषण्णाम् वाहिनीम् दृष्ट्वा सागरस्य निरीक्षणात् आश्वासयामास हरीन् भयार्तान् हरिसत्तमः न विषादे मनः कार्यम् विषादो दोषवत्तरः विषादो हन्ति पुरुषम् बालम् क्रुद्ध इवोरगः यो विषादम् प्रसहते चिक्रमे समुपस्थिते तेजसा तस्य हीनस्य पुरुषार्थो न सिद्ध्यति तस्याम् रात्र्याम् व्यतीतायामङ्गदो वानरैः सह हरिवृद्धैः समागम्य पुनर्मन्त्रममन्त्रयत् सा वानराणाम् ध्वजिनी परिवार्याङ्गदम् बभौ वासवम् परिवार्येव मरुताम् वाहिनी स्थिता कोऽन्यस्ताम् वानरीम् सेनाम् शक्तस्तम्भयितुम् भवेत् अन्यत्र वालितनयादन्यत्र च हनूमतः ततस्तान् हरिवृद्धांश्च तच्च सैन्यमरिन्दमः अनुमान्याङ्गदः श्रीमान् वाक्यमर्थवदब्रवीत् क इदानीम् महातेजा लङ्घयिष्यति सागरम् कः करिष्यति सुग्रीवम् सत्यसन्धमरिन्दमम् को वीरो योजनशतम् लङ्घयेत प्लवङ्गमः इमांश्च यूथपान् सर्वान् मोचयेत् को महाभयात् कस्य प्रसादाद्दारांश्च पुत्रांश्चैव गृहाणि च इतो निवृत्ताः पश्येम सिद्धार्थाः सुखिनो वयम् कस्य प्रसादाद्रामम् च लक्ष्मणम् च महाबलम् अभिगच्छेम सम्भ्रष्टाः सुग्रीवम् च वनौकसम् यदि कश्चित् समर्थो वः सागरप्लवने हरिः स ददात्विह नः शीघ्रम् पुण्यामभयदक्षिणा अङ्गदस्य वचः श्रुत्वा न कश्चित् किञ्चिदब्रवीत् स्थिमितेवाभवत् सर्वा सा तत्र हरिवाहिनी पुनरेवाङ्गदः प्राहतान् हरीन् हरिसत्तमः सर्वे बलवताम् श्रेष्ठा भवन्तो दृढविक्रमाः व्यपदेशकुले जाताः पूजिताश्चाप्यभीक्ष्णशः न हि वो गमने सङ्गः कदाचित् कस्यचित् भवेत् ब्रुवध्वम् यस्य या शक्तिः प्लवने प्लवगर्षभाः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 64तमः सर्गः।